नमस्काराः। नमस्कारः नमस्कारः। इदानीं पाठे काचन अव्यवस्था जाता का इति चेत् अहं श्वः मम ग्रामम् अत्यन्तं पल्ली वर्तते, ग्रामः वर्तते, विलेज्, तत्र गन्तव्यं मया। धर्मशाला। एवम् एकसप्ताहं यावत् तत्र काननपरिसरे अहं भवामि। तत्र इंटरनेट् सम्बन्धः इत्यादिः कोऽपि न भवति। मया कश्चन ग्रन्थलेखनं कर्तव्यं, तत्र एकाकी सन् तत्र ग्रन्थलेखनादि करोमि। तदर्थं 23rd मम आगमनं पुनः 23rd तावत्पर्यन्तं पाठो न भवति। समीचीनं समीचीनं। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमुदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽपि नेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रीगुरुभ्यो नमः। पंचमे अध्याये 11 श्लोकः समाप्तः। द्वादशः अपि समाप्तः, त्रयोदशः अपि समाप्तः। त्रयोदशे किमुक्तं समाधिनानुस्मर यद्विचेष्टितं। समाधिभाषा, गुह्यभाषा, दर्शनभाषा इति भाषाविषयः अस्माभिः दृष्टः। तत्र समाधिभाषया भगवतः चेष्टितं, भगवतः लीला माहात्म्यादिकं वर्णय इति नारदः वेदव्यासं प्रति उवाच। अतोऽन्यथा किञ्चन यद्विवक्षितं पृथग्दृशस्तत्कृतरूपनामभिः न कर्हिचित् क्वापि च दुःस्थिता मतिः लभेत वाताहतनौरिवास्पदम्। भगवतः माहात्म्यस्य वर्णनं यत्र भवति तादृशः ग्रन्थः त्वया रचनीयः। एतद् व्यतिरिच्य अन्येषां विषयाणां वर्णनं क्रियते चेत् तद्व्यर्थम्। पूर्वं काकतीर्थ हंसतीर्थयोः विवरणं दत्तं, वायसं तीर्थम् इति। तत्र केवलम् आधुनिक कादम्बरी नोवेल् इत्यादि ग्रन्थाः भवन्ति खलु, तेषु भगवद्विषयः न भवति, लौकिकः कोऽपि विषयः। तस्य पठनेन पठितॄणां मनसि उद्वेगः जायते, क्षेम शान्ति इत्यादि शान्तिप्रभृति न ज्ञायते, न जायते। तादृशाः ग्रन्थाः एतेषां प्राणिनां मनसि खेदं जनयन्ति, शान्तिं न जनयन्ति, इतोपि अतिशयतया अशान्तिम् एव जनयन्ति। भगवतः चारित्र्यस्य, भगवतः माहात्म्यस्य वा वर्णनं क्रियते चेत् तत्र मनसः शान्तिः भवति। लौकिकशान्तिः न, पारत्रिकशान्तिः। येन यादृशीं स्थितिं प्राप्य मनः उत्तरत्र एनं जीवं स्वर्गादिकं वा अथवा सत्यलोकादिकं वा नयति, तादृशी स्थितिः मनसः भगवद्विषयक कथाचिन्तनया भवितुमर्हति। यदि लौकिकविषयाणां वर्णनं कस्मिंश्चित् ग्रन्थे भवति, तस्य अध्ययनेन एतस्य मनः डोलायमानं भवति। तत्र दृष्टान्तः वाताहत नौरिव, वाताहत नौरिव। नौका तावत् समुद्रे वा नद्यां वा चलति। नौकायाः चलन अवसरे यदि चण्डमारुतरूपः महान् वातः चलति, चण्डमारुतः वाति, तदा नौः न स्थिरतया मार्गे गच्छति, प्रवाहम् अनुसृत्य यत्र कुत्रापि नीतो भवति।
नद्याः अपरं पारं नेतुं न समर्थः भवति। यथा नौका वाताहता वातेन आहता नौका यथा नद्याः अथवा सागरस्य पारं नेतुं न समर्था भवति, तद्वत् भगवतः लीलावर्णनम् अतिरिच्य केवलं लौकिकविषयाणां वर्णनात्मकः ग्रन्थः जीवस्य संसारसागरस्य पारं नेतुं न समर्थाः भवन्ति। संसारसागरस्य अपरः पारः कः? भगवान्, मोक्षः। तादृशमोक्षं प्रति नेतुं ते एव ग्रन्थाः प्रभवन्ति ये भगवतः माहात्म्यं वर्णयन्ति। इदमत्र अत्यन्तं मुख्यम् अवधेयमस्ति यत् लोके अनेकशास्त्राणि भवन्ति। आयुर्वेदं भवति, आयुर्वेदः भवति, धनुर्वेदः भवति, गान्धर्ववेदः नाम सङ्गीतशास्त्रं भवति, स्थापत्यवेदः नाम शिल्पविद्या भवति, सर्पशास्त्रम् इति सर्पविद्या भवति, अश्वविद्या, एवमेव गजविद्या, तथा पाकशास्त्रम्, एवं सर्वत्र गणितशास्त्रं, सिद्धान्तशास्त्रं, सिद्धान्तज्यौतिषशास्त्रं, तत्रापि खगोलविज्ञानम्, एवं सर्वं शास्त्रमस्ति संस्कृतसाहित्ये। एतेषां सर्वेषां शास्त्राणाम् अध्ययनं मनुष्यस्य आनन्दाय भवति। खगोलशास्त्रस्य अध्ययनेन आनन्दः भवति, ज्योतिषशास्त्रस्य अध्ययनेन, सिद्धान्तगणितस्य अध्ययनेन आनन्दः भवति। लीलावतीगणितम् इति विशिष्य गणितं भास्कराचार्येण विरचित लीलावती इति गणितग्रन्थ एव अस्ति। तस्य अध्ययनेन च महान् आनन्दः भवति। परन्तु तेन जातः यः आनन्दः सः सात्विकः इति अस्माभिः अनुभूयते। सात्विक एव आनन्दः, परन्तु सः न पारत्रिकश्रेयसे भवितुमर्हति। श्रेयः द्विविधम्, ऐहिकश्रेयः, पारत्रिकश्रेयः इति। ऐहिकं श्रेयः यद्वर्तते तस्य प्रेयः इति अपरं नाम। श्रेयश्च प्रेयश्च मनुष्यं एतः कठोपनिषदि यमः नचिकेतसं प्रति वदति। श्रेयः प्रेयश्च मनुष्यं एतः, मनुष्यं प्रति श्रेयः अपि पुरतः आगच्छति, मां स्वीकुरु इति श्रेयः आगच्छति। एवं प्रेयः अपि मनुष्यस्य पुरतः तिष्ठति, मां स्वीकुरु इति सोऽपि रञ्जयति। अनयोः मध्ये, श्रेयः प्रेयसोः मध्ये श्रेयः एव मनुष्येण आदर्तव्यं भवति, न तु प्रेयः। प्रेयसः श्रेयसश्च को भेदः? प्रेयः तावत् लौकिकम् आनन्दं जनयति। संसारे सः आनन्देन तिष्ठति, अन्यैः मनुष्यैः सम्बन्धिभिश्च साकम् अत्यन्तम् आनन्देन व्यवहारं करोति। ते च एतस्मिन् स्निह्यन्ति, परस्परं स्नेहसौहार्दादिभावः येषु भवति, आनन्देन जीवनं भवति। परन्तु एतद् जीवनं यद्वर्तते तत् केवलम् ऐहिक आनन्दाय जातं। पारत्रिकं तेन सुखं न भवति। पारत्रिकसुखाय खलु एषः एतत् शरीरं वर्तते। तत्र महाभारते विदुरसंवादे विदुरः वदति, विदुरनीतौ सः वदति, एतस्य शरीरस्य द्वेधा गतिः। शरीरं यदि पतति नाम आत्मनः वियोगः शरीरे भवति, तदा शरीरं वह्नौ वा स्थाप्यते अथवा भूमौ वा गर्ते स्थाप्यते। वह्नौ स्थापितं चेत् भस्म भवति, गर्ते स्थापितं चेत् मृदेव भवति शरीरं। पतितस्यास्य देहस्य काष्ठविष्ठासमस्य च फलानि त्रीणि शिष्यन्ते विद्या कर्म सुता इति महाभारतस्य वचनं। पतितस्य अस्य देहस्य नाम अयं देहः यदा पतितः भवति अर्थात् मृतः भवति, तदा मृतस्य अस्य देहस्य काष्ठविष्ठासमस्य, काष्ठः नाम दारु, यत् भस्म भवति तादृशं दारु, शुष्कवृक्षाः, तेषां च काष्ठसमः भवति अयं पतितो देहः। नाम यदि अग्नौ स्थाप्यते तर्हि भस्मी भवति इत्यर्थः। विष्ठासमस्य च इति, विष्ठा नाम प्राणिनः भुक्त्वा अनन्तरं यत् बहिः निस्सारयन्ति अमेध्यं, तत् विष्ठा इत्युच्यते। काकविष्ठा तथा अश्वविष्ठा, गवां विष्ठा एव करीषः इति अथवा गोमयः इति उच्यते। विष्ठा नाम भक्षणानन्तरं परित्यक्तो भागः। विष्ठा यदि भूमौ पतति किं भवति? मृदेव भवति, किञ्चित् दिवसानन्तरं तन्मृतेव भवति। तद्वत् यदि शरीरं भूमौ स्थाप्यते तर्हि मृण्मयं भवति,
यदि अग्नौ स्थाप्यते तर्हि भस्मीभवति। अतः अयं शरीरः अयं देहः काष्ठविष्ठा समः। तस्य अस्य शरीरस्य फलानि त्रीणि शिष्यन्ते। नश्वरभूतेन शरीरेण त्रीणि फलानि सम्पादयितुं शक्यन्ते। कानि तानि फलानि? शाश्वतभूतानि फलानि त्रीणि कानि इति चेत् फलानि त्रीणि शिष्यन्ते। विद्या कर्म सुताः इति। एका विद्या, द्वितीयं कर्म, तृतीयः सुताः इति। अत्र सुताः इति यद्भवति तद् गृहस्थानां केवलम् उच्यते। तत्रापि सुताः इत्युक्ते न केवलं प्रसवं प्राप्ताः सुताः, येषु धार्मिकश्रद्धा, संस्कृतिप्रीतिः, आध्यात्मिकभक्तिश्च भवति, तादृशाः सुताः यदि भवन्ति तदा ते पिण्डप्रदानतर्पणादिविधानेन पितुः श्रेयःप्रदाः भवन्ति इति। एतस्य शरीरस्य त्यागानन्तरमपि तेषाम् उद्धरणाय एते पुत्राः सत्कर्मशीलाः भवितुम् अर्हन्ति इत्यभिप्रायेण सुताः इत्यस्ति। ततो मुख्यतया उच्यते विद्या कर्म इति। विद्या इत्युक्ते आध्यात्मिकविद्या, न तु लौकिकी विद्या। कर्म इत्युक्ते पुण्यं कर्म। एतत् सर्वं शाश्वतं भवति। मनुष्यः धनं सम्पादयति, सम्पादितं धनं पुण्यरूपेण यदि परिवर्तयति, धर्मरूपेण यदि परिवर्तयति, धर्मकार्येषु विनियुङ्क्ते, तर्हि तद्धर्मरूपेण आत्मना साकं शरीरत्यागानन्तरमपि गच्छति। अतः आत्मनः शरीरस्य त्यागानन्तरमपि सुखं यद्वर्तते तत्र कारणं लौकिकं शास्त्रम् अथवा लोकविवरणं यत्र क्रियते तादृशं शास्त्रं न भवति, केवलम् अध्यात्मशास्त्रं भवति। अतः भगवतः अवतारलीलां केवलं वर्णय इति नारदः वदति। इदानीं शब्दार्थं पश्यामः। अत्र श्लोकेषु कश्चन क्लेशः अस्ति। नाम तात्पर्यार्थः सुकरः भवति, परन्तु शब्दार्थः क्लेशाय भवति येषु श्लोकेषु। अतः अन्यथा किञ्चन यद्विवक्षितम्। अतः नाम पूर्वोक्तात्, अस्माद् इति अतः, अधः शब्दात् तसिल् प्रत्ययान्तः शब्दः, इदं शब्दात् तसिल् प्रत्ययान्तः शब्दः अतः इति। अतः नाम पूर्वोक्तात्। पूर्वोक्तं किं? समाधिनानुवर्णय इति भगवतः लीलां वर्णय इत्युक्तं। तथा च अतः नाम भगवन् लीलावर्णनात् अन्यथा, ततः विभिन्नक्रमेण, नाम केवलं नोवेल् इत्यादिरीत्या कादम्बरी अथवा काव्यं, कुमारसम्भवो रघुवंशादिरूप काव्यं यद्वर्तते तद्वत् केवलं लोकविषयस्य वर्णनं यदि क्रियते, यद्विवक्षितं किञ्चन, यद्विवक्षितं किञ्चन किमपि यत् विवक्षितं वक्तुम् इच्छितम् अथवा ग्रन्थः यदि रचितः तर्हि पृथग्दृशस्तत्कृतरूपनामभिः न कर्हि चित्वापि च दुःखिता मतिः लभेत वाताः तनौरिवास्पदम्। तादृशं विवक्षितं यद्वर्तते, नाम तादृशग्रन्थः यः वर्तते सः पृथग्दृशः। तस्य पठिता कः? लोके विद्यमानः जनः। सः पृथग्दृक्, पृथक् दृक् यस्य सः पृथग्दृक्, तस्य पृथग्दृशः। दृक् नाम ज्ञानं, पृथक् नाम विभिन्नम् इत्यर्थः। विभिन्नदृशः इति। विभिन्नदृशः नाम सः यद्यपि आत्मनि परमात्मनि दृष्टिः तस्य भवेत् खलु, सः परमात्मदृष्टिः इदानीं न भवति, पृथग्दृक् भवति। पृथग्दृक् नाम परमात्मनः व्यतिरिच्य अन्यत्र दृक्, केवलं लौकिकेषु विषयेषु तस्य दृक् भवति। तत्कृतरूपनामभिः, किमर्थं तस्य तादृशा बहिर्दृष्टिः जाता? तत्कृत नाम रूपनामभिः। तत् नाम एतेन विरचितः तादृशः ग्रन्थः, लौकिकविमर्श विचारकः ग्रन्थः। तादृशग्रन्थेन कृतरूपनाम, तादृशग्रन्थेन कृतं रूपं कृतं नाम च। रूपनाम नाम्नोः को भेदः? नाम इत्युक्ते शब्दः, रूपम् इत्युक्ते अर्थः। घट इति नाम, कम्बुग्रीवादिमान् कश्चन पदार्थः अर्थः। एवं सर्वत्रापि वागर्थाविव सम्पृक्तौ इति कालिदासः वदति खलु। वाक्च अर्थश्च परस्परं पार्वती परमेश्वराविव एकस्मिन्नेव देहे यथा भवतः तद्वद् वागर्थौ परस्परं सम्मिलितौ इति। तत्र वाक् एव नाम इत्युच्यते, अर्थः रूपम् इत्युच्यते। रूपनामभिः लौकिकविषयप्रतिपादकग्रन्थेन कृतं यद्रूपं यच्च नाम, एतेषां मनसि सः एव विषयः सर्वदा सञ्चरति, एतेन सः पृथग्दृक् भवति।
भगवन्तं परित्यज्य लोके स्वस्य दृष्टिं प्रसारयति तदा किं भवति न कर्हिचित् क्वापि च दुस्थिता मतिर्लभेत सा मतिः न लभेत न कर्हिचित् लभेत सा दुस्थिता मतिः दुस्थिता नाम दुरवस्थायां विद्यमाना मतिः लौकिक विषयाणां पठनेन एतस्य मनः दुरवस्थां प्राप्नोति नाम भगवद्विषये ध्यान योग समाधि योगादि विषये असमर्था भवति सा मनः तादृशं मनः मतिः वाताहत नौरिव आस्पदं न लभेत आस्पदो नाम स्थानम् आश्रयः भगवद्रूप आश्रये शान्ततया स्थितिः आस्पदः तादृश आस्पदम् आश्रयं येषा मतिः न लभेत कथं वाताहत नौरिव यद्यपि जले नौः गच्छति चेत् अल्पमपि नौकायाः कम्पनं न भवति शान्ततया यथा हंसाः जले तिष्ठन्ति तथा नौः तिष्ठति परन्तु यदा वाताहता भवति नौः तदा आस्पदं न प्राप्नोति आस्पद इत्युक्ते स्वस्य स्थितिः दृढस्थितिं न प्राप्नोति तद्वत् अस्माकं मनः अपि लौकिकस्य विषय आकर्षकस्य ग्रन्थस्य अध्ययनेन शान्तस्थितिं न प्राप्नोति अत एव प्राचीनाः ऋषयः वदन्ति भवन्तः वेदम् अध्ययनं कुर्वन्तु वेदाङ्गानाम् अध्ययनं कुर्वन्तु पुराणादीनाम् अध्ययनं कुर्वन्तु परन्तु पुराणेषु अपि केषाञ्चन पुराणानाम् अध्ययनं मा कुर्वन्तु इति तत्र सात्विक राजस तामस भेदेन पुराणेषु प्रभेदः भवति तामसभेद पुराणानि इति किमर्थम् उच्यन्ते इत्युक्ते तत्र अनेकाः कथाः आगच्छन्ति ताः कथाः अस्मान् लौकिकविषयेष्वेव आकर्षितान् कुर्वन्ति यासां कथानाम् अध्ययनेन मनुष्याः लौकिकेष्वेव विषयेषु आसक्ताः भवन्ति ताः कथाः तामसाः इत्युच्यन्ते येषाम् अध्ययनेन लौकिकः आनन्दः भवति पारत्रिक आनन्दाय साधकं तन्न भवति तादृश्यः कथाः यत्र भवन्ति राजसाः इति तेषां व्यवहारः परन्तु भागवत नारद पुराणादीनां किमर्थं सात्विकत्वव्यवहारः इत्युक्ते एतेषाम् अध्ययनेन मनुष्यस्य मनसि अहंभावः निरस्तः भवति मनसि शान्तता तिष्ठति भगवद्भक्तिः उद्भवति अनया भक्त्या भगवज्ञानम् अधिकं सम्पत्स्यते इत्यभिप्रायेण भागवतादिपुराणानां सात्विकत्वम् उच्यते जुगुप्सितं धर्मकृतेऽनुशासनं स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इतीतरस्थितो न मन्यते तस्य निवारणं जनः पुनः नारदः वदति लौकिकविषयस्य वर्णनं जुगुप्सितम् इति इदानीं बाणभट्टस्य कादम्बरी इति अत्यन्तं सुचिरः ग्रन्थः एवं दण्डिनः दशकुमारचरितम् इति एकः ग्रन्थः अत्यन्तं सम्यक् अस्ति संस्कृतसाहित्येषु तस्य विशिष्टं स्थानमस्ति स एव दण्डी काव्यादर्श इति ग्रन्थमपि रचयामास तत्र दशकुमारचरितं यद् यदस्ति महान् ग्रन्थः तत्र सः राजपुत्राणां कथां लिखति बालानाम् अत्यन्त प्रीतिकरी कथा सा परन्तु तस्याः कथायाः उद्देश्यं किं केवलं टाइम पास कालक्षेपः तस्य पठनेन कालः निरन्तरं गच्छति कालः एतावान् कालः गतो वा इति अस्माकमेव आश्चर्यं भवति तथा अस्माकं मनः आकर्षयति केवलं कथा तत्र किमपि प्रयोजनं नास्ति लौकिकज्ञानमपि नागच्छति भगवत्तत्त्वज्ञानं सुतरां नागच्छति तत्र नीतिः अपि काचन नास्ति केवलं कथा इदानीं तत्र CID कथाः भवन्ति खलु पत्तेदारी तत्र पोलीस् कथा इत्यादयः भवन्ति खलु तेषां पठनेन जनानां केवलम् आनन्दः भवति तेन प्रयोजनं किमपि न भवति केवलं कालक्षेपः भवति तादृश्यः कथाः अस्माकं कविषु पूर्वं विरचिताः सन्ति तादृशी कथा यदि त्वया विरच्यते अयि वेदव्यासा त्वं तादृशीं कथां मा विरचय जुगुप्सितं धर्मकृतेऽनुशासनं
तत्र धर्मः द्विविधः, प्रवृत्तिधर्मः निवृत्तिधर्मः इति। अत्र धर्मशब्देन प्रवृत्तिधर्मः उच्यते। धर्मकृते नाम प्रवृत्तिधर्मकृते। प्रवृत्तिधर्मः नाम लोके व्यापारव्यवहारादिकं कुर्वन् स्वस्य गृहस्य च जीवनं यथा सम्यक् गच्छेत् तथा व्यवहारः, एषः धर्मः प्रवृत्तिधर्मः। प्रवृत्तिधर्मकृते यदि अनुशासनं क्रियते, अनुशासनं नाम ग्रन्थरचनपूर्वकम् आदेशः, एवं वर्तितव्यम् इति अनुशासनं। तादृश अनुशासनं यदि क्रियते तर्हि तत् जुगुप्सितं। जुगुप्सा तत् समीचीनं नास्ति इति सर्वेपि गर्हणं कुर्वन्ति। कुतः इति चेत् स्वभावरक्तस्य महान् व्यतिक्रमः। मनुष्यस्तावत् एतस्मिन् विषये स्वभावतः एव अनुरक्तः अस्ति। किं वक्तव्यं, मध्याह्नकाले सम्यक् भोजनं कर्तव्यम् इति शास्त्रे वक्तव्यं वा? मनुष्यः तत्र स्वयम् आसक्तः अस्ति, तत्र शास्त्रे किमर्थं तद्वक्तव्यं? स्वभावरक्तस्य, स्वभावतः एव तस्य भोजनादिषु आसक्तिरस्ति। तत्र किमर्थं शास्त्रे प्रतिदिनं द्विवारं भोजनं कर्तव्यम् इति शास्त्रे वक्तव्यं वा? स्वभावरक्तस्य, यत्र स्वभावेनैव अनुरागः वर्तते तद्विषये, तत्र आसक्तः वर्तते, तस्य पुनः तेषु एव आसक्तिः यथा जायेत तथा त्वया क्रियते चेत् ग्रन्थः अयं महान् व्यतिक्रमः। सामान्यजनाः दण्डिप्रभृतयः तथा लिखन्ति चेत् लिखन्तु नाम भवान् कीदृशः वेदव्यासः, चतुर्णां वेदानां व्यासं कृत्वा लोके सर्वेषां धर्मप्रतिष्ठापनं चकार। तादृशमेव ग्रन्थं पाण्डवाः कौरवाश्च परस्परं ताडयन्ति इति। केवलं किं भ्रातरः ताडयन्ति भूम्यर्थं धरण्यर्थं ते परस्परं कोलाहलं कुर्वन्ति इत्येतादृशी कथा त्वया लिख्यते चेत् अयं महान् व्यतिक्रमः। एषः व्यतिक्रमो नाम क्रमं परित्यज्य यत् कृतं तत् व्यतिक्रमः, एवं न कर्तव्यम् इत्यर्थः। अत्र एतत्तु अस्माभिः ज्ञातव्यम्। इदानीं व्यासेन महाभारतादिरचनं कृतं, तत् न अलं सम्यक् नास्ति, भागवतं रचय इति नारदः अत्र वदति। तर्हि महाभारतम् अत्यन्तं कनिष्ठं वा? वस्तुतः भागवतग्रन्थादपि महाभारतस्य प्राधान्यं वर्तते। कदाचित् वेदव्यासः चिन्तयामास, मया एतावत् ग्रन्थाः विरचिताः, येषु ग्रन्थेषु कः महान् वर्तते इति ज्ञातव्यम् इति चिन्तयित्वा सः एकां तुलां स्वीकृत्य, तुला नाम ज्ञायते खलु, तुलां स्वीकृत्य तुलायाम् एकत्र महाभारतं स्थापयामास। महाभारतं नाम न पुस्तकम्, एकस्मिन् तुलसीपत्रे महाभारतस्य शक्तिम् आवाह्य तुलसीपत्रं स्थापयामास, नाम महाभारतम् एकत्र स्थापयामास। अन्यत्र तुलायां तस्य समः कः भवति इति चिन्तयित्वा तत्र वेदचतुष्टयं स्थापयामास। वेदचतुष्टयं स्थापितं चेदपि तस्य भारः महाभारतेन समं नाभूत्। तदनन्तरं तत्र पुराणानि भागवतसहितानि 18 पुराणानि स्थापयामास। तावता अपि महाभारतस्य तुल्यं नाभूत्। तदनन्तरं एषः ब्रह्मसूत्रम् अपि तत्र स्थापयामास, तदानीमपि महाभारततुल्यं नाभूत्। महाभारतमेव अत्यरिच्यत इति महत्वाद् भारवत्वाच्च महाभारतमुच्यते इति। महाभारते एव निरुक्तमस्य यो वेद सर्वैः पापैः प्रमुच्यते इति महाभारते एव उच्यते। एषा कथा वेदव्यासेन। तदर्थम् एतस्य महाभारतम् इति नाम आगच्छत्। महत्वात् भारवत्वाच्च महाभारतम्। इदं महत् एवं भारोपेतं, भारेण ततं भारतम् इति महाभारतम् इति एतदर्थम् एतस्य नाम आगतम् इति तदेव वदति। वस्तुतः भरतवंशसञ्जातानां कथा अत्र वर्तते इति महाभारतं तत्। महत्वात् भारवत्वाच्च महाभारतम् इत्येवम् अन्वर्थं नाम एतत् इति स्वयं वेदव्यासः आह। तथा च महाभारतस्य माहात्म्यं वर्तते एव। अथापि सामान्यजनाः ये वर्तन्ते ते महाभारतस्य पठनेन भगवति श्रीकृष्णे भक्तिं प्राप्नुवन्ति इति नास्ति निश्चयः। ते महाभारतं कथं जानन्ति? तत्र भ्रातरः परस्परं कोलाहलं कृतवन्तः। तत्र 11 अक्षौहिणी सैन्यम्, अत्र 9-7 अक्षौहिणी सैन्यं। कृष्णः मध्ये युद्धस्य विरामार्थं प्रयत्नं चकार, परन्तु सः एव तत्र पराजितः अभूत्। भगवद्गीता अपि व्यर्था अजायत इत्येवं कथमपि चिन्तयन्ति। महाभारतं स्पष्टतया न कोऽपि जानाति।
तत्र श्रीकृष्णस्य माहात्म्यं स्पष्टतया न जानाति। कुत इति चेत् महाभारतम् अत्यन्तं गूढो ग्रन्थः, रहस्यग्रन्थः वर्तते। तत्र सर्वस्य विषयस्य भगवन् माहात्म्यस्य स्फुटतया प्रतिपादनं न दृश्यते। तदर्थं समाधिनानुस्मर त्वं श्रीमद्भागवतम् अवश्यं रचय इति नारदः अत्र वदति। जुगुप्सितं धर्मकृतेऽनुशासनं स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इति इतरस्थितो न मन्यते तस्य निवारणं जनः। त्वं महान् असि वेदव्यास, त्वमेव यदि लोके व्यवहारं बोधयति जनान् प्रति, नाम लोकाकर्षणयुत वाक्यं ग्रन्थे रचयसि, तर्हि सः जनः भगवतः तत्त्वचिन्तनाय नैव आयास्यन्ति। यद्वाक्यतः यस्य वेदव्यासस्य वाक्यतः एतादृश ग्रन्थात् धर्म इतीतरस्थितः, यद्यपि सः इतरस्थितः अर्थात् भगवती अनुरक्ताः आसन् इति स्वीकुर्मः, तादृशः जनः, इतरस्थितो जनः धर्म इति भवता उक्तः एषः लोकमर्यादा एव धर्मः इति ज्ञात्वा तस्य निवारणं, नाम लोके व्यवहारस्य निवारणं, लोकात् निवृत्तिं न मन्यते, न कदापि चिन्तयति। किमर्थं लोके सर्वोपि मग्नः भवति, लोकात् बहिः न चिन्तयति, भगवत् तादात्म्यं वा भगवतः भगवतः सान्निध्य प्राप्त्यर्थं वा प्रयत्नमेव न करोति। एतेन महान् व्यतिक्रमः भविष्यति। अतः श्री वेदव्यास, त्वं सर्वेषामपि मोक्षप्राप्त्यर्थं निश्रेयसाय यदपेक्षितं तादृशम् एकं ग्रन्थं रचय इति उत्तरत्र नारदः वेदव्यासं प्रार्थयते इति विषयः। इदानीं 15 श्लोकाः जाताः। इतः परं 16 श्लोकः इतः 7 दिवसानन्तरं, नाम 24th भविष्यति। 7 दिवसानन्तरं 24th। एवं नमस्कारः। धन्यवादः। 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 Спасибо.